याचकस्य चातुर्यम्। चित्रपुरं नाम नगरम् आसीत्। तत्र प्रवरसेनः नाम नृपः राज्यं करोति स्म। सः राजा अतीव दयालुः। सः याचकेभ्यः विपुलं धनं यच्छति स्म। अतः नैके याचकाः धनेच्छया चित्रपुरम् आगच्छन्ति स्म। अथैकदा तस्य राजसभां कश्चित् दरिद्रः याचकः आगच्छत्। सः याचकः द्वारे अतिष्ठत्। द्वारे स्थितं तं याचकं दृष्ट्वा एकः राजदूतः तमपृच्छत्, कः त्वम्? अत्र किमर्थम् आगतः? अहं धनञ्जयः नाम ब्राह्मणः। भिक्षाटनं करोमि। ग्रामात् ग्रामं गत्वा भिक्षां याचे। सर्वत्र अस्य नृपस्य दानविषये प्रशंसा श्रुता। अतः नृपं मेलितुम् अहम् अत्र आगतः इति याचकः अवदत्। दूतः सभां गत्वा याचकस्य विषये नृपाय अकथयत्। प्रवेशयतम् इति नृपः आदिशत्। दरिद्रः याचकः राजसभां प्राविशत्। सः नृपम् अवन्दत। नृपः तमपृच्छत्, कुतः आगच्छसि भोः? कैलासात् आगच्छामि देव। भवतः विषये बहु श्रुतम्। सर्वत्र जनाः भवतः दानशूरतां प्रशंसन्ति। भवत्सदृशः नृपः जगति दुर्लभः एव इति सर्वे वदन्ति। अतः एव भवद्दर्शनार्थं कैलासप्रदेशात् कतिपयानि योजनानि लङ्घयित्वा अत्र आगच्छामि इति याचकः उदतरत्। राजा मनसि अचिन्तयत्, अहो, विचक्षणः खलु अयं ब्राह्मणः। मम प्रशंसां कृत्वा धनम् इच्छति। अस्तु, परीक्षेतं कियान् चतुरः अस्ति इति जानीयाम्। सः ब्राह्मणम् अपृच्छत्, एवं वा? कैलासात् आगच्छसि? तर्हि कथय, अपि भगवान् शिवः कुशलः? याचकः उदतरत्, शिवस्य कुशलतायाः तु प्रश्नः एव न उद्भवति। सः तु दिवङ्गतः। विस्मितः नृपः अपृच्छत्, किं? शिवः दिवङ्गतः? कथमेतत्? आम्, तस्य मरणं तु वर्षपूर्वम् एव आरब्धम्। अधुना समाप्तिम् अगच्छत् इति याचकः प्रत्युत्तरं दत्तवान्। राजा किञ्चित् विचिन्त्य अवदत्, किं वदसि त्वं? कथं सम्भवति एतत्? स्पष्टीकुरु। सः याचकः स्पष्टीकर्तुं प्रारभत। शृणोतु महाराज, शिवः हरिहररूपः। अर्धः हरिः, अर्धः हरः च। अतः अर्धं शरीरं विष्णुः नाम हरिः अहरत्। न केवलं तत्, अपि तु शिवः अर्धनारीश्वरः अपि। अतः पार्वती अन्यम् अर्धं शरीरं नीतवती। इदानीम् अवशिष्टाः तु तस्य अलङ्काराः, गुणाः च। चन्द्रः, गङ्गा च इति तस्य आभूषणे आकाशेन नीते। अनन्तरं तस्य गुणाः एव अवशिष्टाः। तानपि अन्ये जनाः विभज्य अनयन्। सम्भ्रान्तः राजा अपृच्छत्, अन्ये के? चतुरः सः याचकः उदतरत्, भवान् तथा च अहम्। एतत् श्रुत्वा राजा आश्चर्यचकितः। याचकः पुनः अवदत्, दानशूरता, उदारता, वीरता च एते गुणाः भवता आनीताः। अन्ते भिक्षोः शिवस्य एकः गुणः अवशिष्टः। तम् एव गृहीत्वा अहं भूलोके भ्रमामि, भिक्षाटनं च करोमि। याचकस्य एतं युक्तिवादं श्रुत्वा राजा अतीव प्रसन्नः। सः तस्मै याचकाय सन्मानेन धनम् उपहारान् च अयच्छत्। धनञ्जयः अपि स्वस्य नाम सार्थवत् कृतवान्।